रक्षिष्यामि रक्षस्व मां पदे पदे। ओम विश्वक्सेनाय नमः। ॐ सकल विबुध प्रौढ सैन्याधिनाथाय नमः। ओम मुद्राधराय नमः। ॐ चक्रधराय नमः। ओम शङ्खधराय नमः। ॐ दण्डधराय नमः। ओम मेघश्यामाय नमः। ॐ सुमणिमकुटाय नमः। ओम पीतवस्त्रधराय नमः। ॐ शुभाङ्गाय नमः। ओम दलितदनुजाय नमः। ॐ सूत्रवती समेताय नमः। ओम परोमात्र इति ध्रुवम्। ॐ परोमात्रय धनुरारुधाना मदेमहित्वमन्वश्नुवन्ति उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वं परमस्य वित्से। वनस्पत्युद्भवे दिव्यैर्नाराजन्धैः सुसंयुतः। आग्नेयस्सर्वदेवानां धूयोऽयं प्रतिगृह्यता। विश्वक्सेनाय नमः। धूपमाघ्रापयामि त्रिदेव इति दीपम्। ॐ त्रिदेवः पृथिवीमेष एताम् विचक्रमे शतच्च संवहित्वा प्रविष्टुरस्तु तवसस्तवीयान् श्रेयःगुह्यस्य स्थविरस्य नाम। कार्यं विभक्ति संयुक्तं वह्निना योजितं प्रियम्। गृहाणमङ्गलं दीपं त्रैलोक्यनिरामः। दीपं प्रयच्छामि देवाय परमात्मने। पाहि मां नरकात् घोरात् दिव्यज्योतिर्नमोऽस्तु ते। विश्वक्सेनाय नमः। साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। तदस्य प्रियमिति नैवेद्यम्। ॐ तदस्य प्रियमभिबाधो अस्याम् नरो यत्र ते भयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः। विश्वक्सेनाय नमः। नैवेद्यं समर्पयामि। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, आचमनीयं समर्पयामि। विचक्रमेति ताम्बूलम्। ॐ विचक्रमे पृथिवी मेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयोजनासः उरुक्षितिं सुजनिमाचकार। फलैश्च कर्पूरैर्नागवल्लीदलैर्युतम्। मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यता। शिवते विश्वक्सेनाय नमः। दिव्यताम्बूलं समर्पयामि। मूर्धानं दिव इति मन्त्रपुष्पम्। ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। शिवते विश्वक्सेनाय नमः। सुवर्णमन्त्रपुष्पं समर्पयामि। अनया ध्यानावाहनादि षोडशोपचार पूजया विश्वक्सेन सुप्रीतः सुप्रसन्नो वरदो भूत्वा उत्तरे कर्मण्यविघ्नमस्ति। विश्वक्सेन सुप्रीतः सुप्रसन्नो वरदो भवतु। विश्वक्सेन प्रसादं यजमानः शिरसा गृह्णीयात्। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। शोभनकाले पुनरागमनाय च। మహాలక్ష్మీ నృసింహ ప్రభువు కళ్యాణ మహోత్సవాన్ని భక్తజనులందరూ ఆస్వాదించడం కోసమని, ప్రత్యక్ష వ్యాఖ్యానాన్ని నెరపడం కోసమని మనకి తిరుమల వేద పాఠశాలలో అధ్యాపకులుగా ఉండేటువంటి బ్రహ్మశ్రీ వేదమూర్తులు పవనకుమార శర్మ గారు, అలాగే మన గోదావరి తీరం రాజమండ్రిలో ఉండేటువంటి ఆ పుల్లెల సత్యనారాయణ శర్మ గారు, వారు సంస్కృత అధ్యాపకులుగా పనిచేసి పదవీ విరమణ చేసినటువంటి వారు. వారు ఈ వ్యాఖ్యానాన్ని నిర్వహించడానికి విచ్చేశారు. మన ప్రార్థన మేరకు వారు ఆ పవనకుమార శర్మ గారు విశ్వక్సేన ఆరాధనాన్ని కాస్త వివరించండి. సుందరాయ శుభాంగాయ మంగళాయ మహౌజసే సింహశైల నివాసాయ శ్రీ నృసింహాయ మంగళం. సింహాచలాధీశ్వరుడైన స్వామివారి కళ్యాణ మహోత్సవం అత్యంత వైభవంగా.